मूढै प्रकल्पितं दैवं तत्परास्ते क्षयं गताः प्राज्ञास्तु पौरुषार्थेन पदमुत्तमताङ्गताः। अयि सौभागिकाः पुरुषार्थ सम्पद्युताः अस्मत् प्रेक्षकाः एषा अहमस्मि प्रज्ञा अभिवादये भवतः। अहमस्मि नीतीश भारद्वाजः अभिवाद्यन्ते उद्यमवन्तः भाग्यवन्तः भवन्तः दर्शकाः मया। नूतने एतस्मिन् वर्षे नूतनोत्साहेन नवोल्लासेन अभिनव हृदयेन अपास्त समस्तातीत व्यतीततया निर्मलीकृत भावैः सम्भाजयामि भवतः। प्रज्ञे सत्यमुक्तं भवत्या। एतेन समं नवैः सुगुणैः अस्माभिः स्वात्मा अलङ्करणीयः। इममेव निहितार्थं सुभाषितमेतत् स्फोरयति। गुणेष्वैव हि कर्तव्यः प्रयत्नः पुरुषैः सदा गुणयुक्तो दरिद्रोऽपि नीश्वरैर्गुणैः समः। मनुष्यों को सदा गुण प्राप्ति का प्रयत्न करना चाहिए, क्योंकि गुणी दरिद्र भी गुणहीन धनिकों के समान नहीं अपितु उनसे बढ़कर हैं। We should always seek noble qualities, as even a poor person with good qualities is considered a greater human being than the ones having tons of wealth but no noble quality. वर्षस्य समारंभे अभिनव संकल्पेन प्रसादीकृत मानसाः लोकाः आत्मोन्नत्यै प्रयतन्ते। भवतु नाम प्रज्ञे। अथेदानीम् अस्मदीयाः दर्शकाः वैश्विक क्रियाकलापं दिदृक्षवः चिराय प्रतीक्षन्ते। अस्तु, तत्र जानीमो वयं काः काः वैश्विक घटनाः जगति नावीन्यम् आपादयन्ति इति। एतदर्थं संसरामः प्रवाहि वार्ता प्रभागं प्रति। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्यां राज्यानां मुख्य सचिव स्तरीयस्य राष्ट्रिय सम्मेलनस्य अध्यक्षतां कृतवान्। नूनं हि केन्द्र राज्य प्रशासनयोः सहभागितां सुदृढीकर्तुम् एतत् सम्मेलनं महत्वपूर्णं सोपानम् अस्ति। जनवरी मासस्य 8 दिनाङ्कात् 10 दिनाङ्कं यावत् प्रवासि भारतीय दिवसस्य आयोजनम् इन्दौर नगरे अनुष्ठीयते। 70 देशेभ्यः 3,500 जनाः एतदर्थं पञ्जीकरणं कृतवन्तः। गुयाना देशस्य राष्ट्रपतिः अत्र कार्यक्रमे मुख्यातिथिः भविष्यति। एतस्मिन् अवसरे प्रधानमन्त्री मोदी गुयाना सूरीनाम राष्ट्रपतिभ्यां सह अपि द्विपक्षीयस्तरीयं वार्तालापं करिष्यति। माइक्रोसॉफ्ट संस्थायाः मुख्य कार्यपालकाधिकारी सत्या नडेला इत्येषः प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिलितवान्। आंकिकीय जगतः सतत परिवर्तनस्य नेतृत्वक्रमे स्थायी समावेश संयुतायाः आर्थिक वृद्धेः विषये भारत प्रशासनेन परिपालितान् उपक्रमान् प्रेरकान् निरूप्य सः अवदत्, भारतस्य डिजिटल इंडिया इत्येषा दृष्टिः अस्माभिः विशेषतः साकारतां प्रापयिष्यते इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः आबूपर्वतस्थे ब्रह्मकुमारी संस्थाने ध्यानावलम्बनं कृतवती। राष्ट्रपतिद्वारा संस्थानस्य अन्ताराष्ट्रिय मुख्यालयस्य पाण्डव भवनस्य स्मारकस्थले ब्रह्मबाबा इति स्मारकस्थले समाधिस्थल शान्तिस्तम्भे च पुष्पाञ्जलिः अर्पितं गतः। उत्तराखण्डस्य चमोली जनपदस्य जोशीमठस्थले भूस्खलनेन 500 कुटुम्बेन सह अनेकानि भोजनावास भवनानि अपि दुष्प्रभावितानि। सेनायाः साहाय्येन प्रशासनद्वारा भूस्खलन प्रभावित क्षेत्रेषु निवसन्तः वीरभटाः तेषां परिवाराः च सुरक्षितस्थानेषु प्रापिताः। नवदिल्ल्यां G20 इत्येतेन एव समूहतः सम्बद्धस्य Y20 इत्येतस्य शिखर सम्मेलनस्य पूर्वावलोकन कार्यक्रमे केन्द्रीय युवकार्यक्रम क्रीडामन्त्रिणा अनुराग सिंह ठाकुरेण Y20 इत्येतस्य एव विषयवस्तु प्रतीकचिह्नम् अन्तर्जालफलकं च विमोचितम्। एवं भारतं प्रथमवारं Y20 इत्येतस्मै शिखर सम्मेलनाय आतिथ्यं करोति। शैत्याधिक्यस्य मध्ये प्रयागराजनगरे माघमेलकम् आरब्धमस्ति। पौषपूर्णिमायां समेलकं संगमस्थलं सम्प्राप्य भक्तैः आस्थायाः अवगाहनं कृतम्। कोरोना रोधि नियमानां पूर्णतः परिपालनपूर्वकं मेलने भक्तानां प्रवेशः कार्यते। भारतं संयुक्तराष्ट्रमञ्च सम्बद्धस्य आन्तरिक सुरक्षा बलस्य प्रतिभागिरूपेण अव्ययी नगरे भारतीय महिला शान्तिसैनिकानाम् एकः समूहः नियोजयेत्। भारतीय दले 2 अधिकारिणौ अन्ये 25 पदाधिकारिणः च भवेयुः।
भारतेन 2017तमे वर्षे लाइबेरिया देशे प्रथमं महिला शान्तिसेनादलं नियोजितम् आसीत्। अपि भवती जानीते यद् विश्वस्मिन् विश्वे सर्वदिक्षु गीताज्ञानस्य प्रचारः प्रसारः वर्धतेतरामिति? विदितमेवेतत् ननु नीतीश, तत्र निखिल मानव समुदायः गीतामृतं निपीय ज्ञान कर्म भक्ति योगैः संसार विषदिग्ध मनोजालं विशीर्य आत्मानं समुद्धरति। आम्, गीताज्ञानस्य प्रासंगिकता समसामयिके एतस्मिन् विश्वे नितरां वरिवर्ति। गीतायाः आध्यात्मिक ज्ञानम् अधिकृत्य अहमदाबाद नगरे अक्षर पुरुषोत्तम दर्शन संवर्धकं विचार गोष्ठी वैशिष्ट्यं प्रस्तूयते विशेष वृत्तमुखेन। भारत भारती शोभा भासकाः आध्यात्मिक भुवन भास्कराः प्रमुख स्वामी महाराज वर्याः कोटिशः जनानां हृदय कमलेषु प्रभासन्ते। तेषां प्रेरणा प्रदानि वैदिक ज्ञानानुसंधान पराणि सुवचनानि कथं जागतिकानां राष्ट्रहितं जनसौख्यं सामाजिक सौहार्दं वैयक्तिक सर्वांगीण विनिर्माणं पारमार्थिक प्रबोधनं च कुर्वन्ति एतस्य सविशेषं निदर्शनं गुर्जर प्रदेशीये प्रमुख स्वामी नगरे कोटिशः श्रद्धालुभिः कृतम्। प्रमुख स्वामी नगरे जनाः पश्यन्ति, शृण्वन्ति, अनुभवन्ति च उत्तम जीवनचर्यां विविध प्रदर्शनी माध्यमेन। अत्र सन्ति आयोज्यमानाः वैदिक संस्कृति परम्परानुस्यूताः महायागाः विश्व शान्तये। प्रमुख स्वामी नगरस्य दिवा वैभवं तु शोशुभ्यते परम कल्याणाय एव, परञ्च निशा शोभा तु राराज्यते महदानन्दाय। देशस्य संस्कृत विश्वविद्यालय कुलपतिभिः प्रमुख स्वामी महाराजानां वरीवस्या सनातन धर्म ज्योतिः इति समर्पण पत्र माध्यमेन समनुष्ठिता। सहैव एतैः अक्षर पुरुषोत्तम दर्शनस्य सिद्धान्ताः एकस्याम् अन्ताराष्ट्रिय संगोष्ठ्यां सुचर्चिताः। अत्र एव महोत्सवे संस्कृत विद्वत् कुलेन संस्कृतस्य सार्वभौमिकोदयस्य कृते अपि विहिता विशिष्टा चर्चा। प्रमुख स्वामी महाराजानां शताब्दी महोत्सवे आयोजितायाम् अक्षर पुरुषोत्तम दर्शन विद्वत् संगोष्ठ्यां संस्कृत विद्वद्भिः ऐक्यभावेन विश्ववारायाः वैदिक परंपरायाः श्रेष्ठत्वं प्रतिपादितं, वैश्विक कल्याणाय ऊर्ध्वचेतना प्रकाशनाय च। निश्चयेन इयं वैदिक दार्शनिक परंपरा भविष्यति श्रेष्ठा, समाजाय प्रेष्ठा, संस्कृत संस्कृति रक्षणाय च ज्येष्ठा। वार्तावल्ये सुनीलः जोशी, डीडी न्यूज़, अहमदाबाद नगरम्।
दर्शकाः, वृत्तमेतत् आकर्ण्य नूनमेव भवन्तः हृष्टचेतसः सम्पन्ना इति मन्यते। नीतीश, दर्शकानां चेतसः सम्प्रसादाय अन्यमपि वृत्तविशेषं वयं समानयामः। अस्तु, वृत्तविशेषः नवः कः? संस्कृतसाहित्यसम्पदं संवर्धमानेन विदुषा धीमता कुलदीप शर्मणा सुकुमारमतिभ्यः बालेभ्यः बालसाहित्यप्रवर्धकः कवितासङ्ग्रहः विरचितः। तदर्थम् असौ साहित्याकादम्या संस्कृतवर्गे बालसाहित्यपुरस्कारेण सभाजितः। तस्य एव विदुषः कवेः श्रीमतः कुलदीपशर्मणः विशेष साक्षात्कारम् अत्र भवतीनां पुरस्तात् वयं पुरस्कुर्मः। साहित्याकादम्याः संस्कृतवर्गे बालपुरस्कारेण सभाजिताय आचार्याय कविवर्याय कुलदीप शर्मा महोदयाय सस्वागतं सवर्धापनं च नमः। नमांसि। महोदय, मम प्रथमः प्रश्नः एषः एव यत् यः पुरस्कारविशेषः भवता आप्तः अस्ति, तत्र नाम कवितासङ्ग्रहः भवता लिखितः, तस्य किं वैशिष्ट्यमस्ति तस्मिन् विषये कृपया अस्मदीयदर्शकान् विज्ञापयतु। अवश्यम्। एतद् वस्तुतः प्रहेलिका पद्यानां कश्चन सङ्ग्रहः अस्ति यच्च मयैव रचितः। तत् इतिहासं किञ्चित् वदामि चेत् अहं प्रथमतः एकं लेखं लेखितुम् इष्टवान्। तस्मिन् लेखे संस्कृतप्रहेलिकानाम् इतिहासं किञ्चित् विवरणितुम् इष्टवान्, किन्तु तत्र यदा प्रहेलिकानाम् उद्धरणानि दत्तानि तर्हि बहुधा नैकेषु ग्रन्थेषु कतिचन एव पद्यानि मुहुर्मुहुः दृष्टानि। वस्तुतः प्रहेलिका साहित्यस्य वैशिष्ट्यं किं भवति? बालस्तावत् क्रीडासक्तः इति अस्माकं प्रसिद्धमेव। अतः क्रीडया यदि ज्ञानं लभते तर्हि ततः उत्तमं किमपि भवितुं नार्हति। अपि च प्रहेलिका तादृशं साहित्यं भवति यद्द्वारा बालकानां ज्ञानस्य, अवबोधसामर्थ्यस्य पुनश्च चिन्तनशक्तेः एतेषां त्रयाणामपि सकृदेव परीक्षणं भवितुम् अर्हति। तर्हि ईदृशम् उत्तमं साधनमस्ति प्रहेलिका। मया एवं चिन्तितं यत् कुतो न अभिनवप्रहेलिकाः स्युः, यतोहि छन्दोनिर्माणे काचित् गतिरस्ति, अतः एकं प्रहेलिका शतकं किञ्चित् भवतु इति विचारः आगतः। एतत् कृते एकं मोबैल् एप् अपि मया साधितमस्ति। अस्तु। किन्तु तत् एप् द्वारा यत् मया जनानां कृते उपस्थापितं तत् पुस्तकरूपेणापि भवतु इति मम एकस्य मित्रस्य प्रोफेसर् रागमुरलीकृष्णवर्यस्य परामर्शः आसीत्। तदनुगुणम् अहम् एकं पुस्तकं लेखितुम् इष्टवान्। तच्च पुस्तकं भवतां पुरतः इदानीं सचित्रं प्रहेलिकाशतकम् इति रूपेण अस्ति। अस्तु, तर्हि नाम द्वित्रान् श्लोकान् सोदाहरणरूपेण अत्र पुरस्कर्तुं भवान् शक्नोति, येन बालाः येऽपि दर्शकाः सन्ति तेऽपि अवगच्छेयुः किञ्चित्। नारायण महोदय, एवमस्ति यत् यथा शिक्षाशास्त्रे मन्यते सरलात् कठिनं प्रति ज्ञानस्य प्राप्तिः भवति। अतः अस्मिन् प्रहेलिकाशतके मया 100 प्रहेलिकापद्यानि तु रचितानि, किन्तु तेषां क्रमः सरलात् कठिनं प्रति स्थापितः। अत्र प्राथम्येन काश्चन सरल प्रहेलिकाः, केचन मध्यस्तरीय काठिन्यस्तरीयाः प्रहेलिकाः, अपि च अन्ते कठिन प्रहेलिकाः विदुषां तत्र मनोरञ्जनाय। तर्हि सरलं पद्यमेकं श्रावयामि प्रथमतः। देवराजेन सम्बद्धं धनुरस्मि न घातकं बहुवर्णसमाविष्टं वर्षाकाले भवाम्यहम् इत्यस्य उत्तरं यदि अन्वेष्टव्यं तर्हि प्रहेलिकानां चतुर्णाम् अधः एव काचित् वर्गप्रहेलिका अपि दत्ता अस्ति, यतोहि अन्तर्लापिका बहिर्लापिका इति विविधरूपेण प्रहेलिका भवन्ति। तर्हि यत् उत्तरं लेखकस्य अभीष्टमस्ति तदेव उत्तरम् आगच्छेत् इति हेतोः तत्र अधः एव वर्गप्रहेलिका अपि अस्ति। अतः देवराजेन नाम इन्द्रेण सम्बद्धं धनुः अस्मि न घातकं, घातं न करोति, बहुवर्णसमाविष्टं, तत्र नैके वर्णाः अपि भवन्ति, रङ्गाः अपि भवन्ति, अपि च वर्षाकाले भवाम्यहं। वर्षाकाले भवति, सामान्यतया न भवति।
तर्हि एवं रूपेण इन्द्रधनुः एतस्य प्रहेलिकापद्यस्य उत्तरम्। एवमेव सामान्यं यदि द्वितीयं वदामि चेत् तथा भवितुमर्हति, यथा श्वेतं तथा कृष्णं किमपि समराङ्गणम्, अश्वः सन्ति गजः सन्ति रक्तपातो न विद्यते। तर्हि अस्य प्रहेलिकापद्यस्य उत्तरं भवति चतुरङ्गम्। यतोहि यावत् अत्र कृष्णत्वम् अस्ति तावदेव श्वेतत्वमपि अस्ति। अस्तु, चतुरङ्गक्रीडा। सत्यं, चतुरङ्ग, शतरञ्ज इति हिन्द्या यदुच्यते, शतृञ्जयः इत्यपि नाम कथ्यते वा? उच्यते। अतः अस्यां क्रीडायाम् अश्वः अपि सन्ति, गजः अपि सन्ति, किन्तु रक्तपातः नास्ति इति नाम मध्यस्तरीया काचित् पद्यप्रहेलिका। तृतीये तावत् यथा एकं भवितुमर्हति, वाद्यमेकं विचित्रं किं यथा पादस्तथा शिरः, उदरे तनुता तस्य रज्ज्वा बद्धं हि सर्वतः। इत्युक्ते एकं वाद्यमस्ति, तत् किञ्चित् विचित्रं विशिष्टमस्ति। तस्य उदरे मध्यभागे तनुता अस्ति, इत्युक्ते तत्र अधिकं नास्ति तस्य स्वरूपं, किन्तु रज्ज्वा बद्धं हि सर्वतः। तर्हि तादृशं वाद्ययन्त्रं भवति डमरु। तर्हि एवं रूपेण नाम सरलं, मध्यमम् अपि च कठिनं पद्यं मया तत्र शतकरूपेण प्रस्तुतमस्ति। पद्यमालिका काचित् प्रस्तुता अस्ति, यां पठित्वा नाम सरलात् कठिनं प्रति मनोवैज्ञानिकतया छात्राः ज्ञानार्जनं कर्तुम् अर्हन्ति। शोभनं। सरलमध्यमकठिनस्तराणां विषये भवान् चर्चितवान्। भवान् तु स्वयं शिक्षाचार्यः अपि, अथ राष्ट्रियशिक्षानीतेः प्रवर्तनावसरः अपि अस्ति एषः। तर्हि मम प्रश्नः एतेनैव सम्बद्धः अग्रिमः, यत् नाम भवता यानि पुस्तकानि लिखितानि अथवा अन्ये ये कवयः तथा ग्रन्थकाराः वा लिखन्ति बालसाहित्यं, तर्हि तत्र बालाः सम्यक्तया सर्वान् अर्थान् तत्र ग्रहीतुं शक्नुयुः। राष्ट्रियशिक्षानीतेः नाम एतदेव लक्ष्यं, नाम संस्कृतस्य संवर्धनाय, नाम प्रचाराय। तर्हि नाम कीदृशं पुस्तकं लेख्यमस्ति, नाम अपि केवलं नाम क्रीडादीनाम् अथवा यथा नाम केन सम्बद्धं तथा भूतं यद्द्वारा संस्कृतस्य विशेषप्रचारः स्यात्, किञ्चित् बोधयतु अस्मान्। एवमस्ति, बालानां कृते कश्चन बालमनस्कः एव लेखितुं शक्नोति। यथा चरकसंहितायाम् उक्तमस्ति, क्रीडनकानि खलु कुमारस्य अभिरामाणि अप्राणहाराणि अवित्रासनानि स्युः, न हि अस्य वित्रासनं साधु, तस्मात् तस्मिन् रोदति अभुञ्जानेव अन्यत्र विधेयताम् अगच्छत्, राक्षस पिशाच पूतनाद्यानां नामानि आहर्येहता, कुमारस्य वित्रासनार्थं नामग्रहणं न कुर्यात्। अर्थात् बालकानां कृते अस्माभिः बालकवदेव व्यवहारः करणीयः। तेषां मनः अत्यन्तं कोमलं भवति। अपि च यथा भवता उक्तमस्ति राष्ट्रियशिक्षानीतिः, तर्हि अस्यां राष्ट्रियशिक्षानीतौ वस्तुतः सरलमानकसंस्कृतस्य प्रस्तावः वर्तते। यतोहि कठिनतायां कस्यापि स्वाभाविकतया प्रवृत्तिः न भवति। कठिनता अथवा प्रौढता कश्चन विकासक्रमः अस्ति, तत्तु कालान्तरे एव आयास्यति। अतः बालकानां कृते अस्माभिः सरलमानकसंस्कृतेन विषयोपस्थापनं करणीयम्। एतदेव राष्ट्रियशिक्षानीतेः 4थे अध्याये उक्तमस्ति यत् संस्कृतं संस्कृतमाध्यमेनैव पाठनीयम्, अपि च सरलं मानकं च संस्कृतं पाठनीयम्। सरलं मानकम् इत्युक्ते अतीव स्पष्टमस्ति। अतः मानकं तत् स्यात् पाणिनीयव्याकरणस्य परिधौ एव अस्माभिः व्याकरणं प्रयोक्तव्यम्। तेन अस्माकं स्वच्छन्तायाः अथवा संस्कृतस्य रासाय अस्माकं तत्र चेष्टा न स्यात्। एवं रूपेण सरलमानकसंस्कृतम् अस्माकं छात्राणां कृते स्यात्। पुस्तकानि अपि सरलमानकसंस्कृतेनैव लेखनीयानि, येन छात्राः स्वाध्यायं कर्तुं शक्नुयुः। यथा पुस्तकं स्वयं वदति तादृशं पुस्तकं लेखनीयम्। यत् शिक्षाशास्त्रं भवति आधुनिकं, नाम प्राचीनं शिक्षाशास्त्रं यत् अस्माकं नाम वेदाङ्गभूतम् अस्ति, परन्तु आधुनिकाः नाम तत्र विवदन्ते यत् वस्तुतः शिक्षा शब्दस्य ऐक्यं वर्तते वस्तुतः। तर्हि कथमिव भेदः जातः? नाम भवान् शिक्षाचार्यः स्वयं, तर्हि एतस्मिन् विषये नाम बालानां विषये तु चर्चा जाता, इदानीं प्रौढानां विषये अथवा ये मध्यमाः सन्ति तेषां कृते अपि चर्चा स्यात् यत् शिक्षाशास्त्री मध्ये शिक्षायाः किं नाम सामञ्जस्यम् आधुनिकपक्षतः अथवा पारम्परिकपक्षतः। सम्यक्। शिक्षा इति शब्दः वस्तुतः पारम्परिकरीत्या चिन्तयामः चेत् वेदाङ्गेषु गण्यते। तत्र शिक्षा अथवा तैत्तरीयोपनिषदः यदि वचनम् अत्र उपस्थापयामः चेत् शिक्षां व्याख्यास्यामः इति तत्र वचनमस्ति। तर्हि सा शिक्षा वस्तुतः उच्चारणवेदाङ्गविषये अथवा उच्चारणविषये किञ्चित् अस्मान् विशेषतया ज्ञापयति।
कति वर्णाः भवन्ति, कति उच्चारणस्थानानि भवन्ति, कथं वर्णाः उच्चारणीयाः, तत्र प्रातिशाख्येषु किं किम् अस्ति, अतः एतत् सर्वं प्रतिपाद्यं तत्र अस्ति। किन्तु तत्र यथा आधुनिकं शिक्षाशास्त्रं चिन्तयामश्चेत् तत्र तु विशेषतः शिक्षकानां शिक्षा अथवा शिक्षा कथं प्रदातव्या इत्यस्मिन् विषये शिक्षाशब्दस्य प्रयोगः अस्ति। तर्हि वस्तुतः किञ्चिदिव अर्थभेदस्तु अस्ति, तथापि कार्यं तु प्रायः समानमेव। तत्रापि शिक्षणमस्ति शिक्षायाम्, अत्रापि शिक्षणमेव अस्ति शिक्षायाम्। अतः एकस्यैव नाणकस्य पार्श्वद्वयं यथा भवति तथैव एतदपि अस्ति। सत्यं महोदयाः, अत्र भवता नाम बालाः, किशोराः, प्रौढाः नाम सर्वे वृद्धाः अपि, ज्ञानवृद्धाः, बालवृद्धाः अपि ये भवेयुः, नाम तेपि सर्वे नाम भवता प्रेरिताः स्ववचसा, स्वकाव्येन, स्वकाव्यांशेन, अत्र स्वविचारेण। एतदर्थमहं नाम सर्वेभ्यः, सर्वपक्षतः वस्तुतः धन्यवादान् समर्पयामि भवत्कृते। नमो नमः। मम पक्षतः अपि सर्वेभ्यः धन्यवादाः। धन्यवादः। प्रियांसः दर्शकाः, मन्ये ज्ञानवर्धकं साक्षात्कारं वीक्ष्य भवन्तः नितराम् आह्लादम् अनुभूतवन्तः स्युः। सत्यं वदति भवान्। तावत् अग्रे सरामः अग्रिम प्रस्तुतिं प्रति। दर्शकाः, इदानीं गीतानुवाद स्पर्धा विजेतॄणाम् उद्घोषं कुर्मः। डोलारे डोलारे इत्येतस्य गीतस्य अनुवादक्रमे विजेता सपरिष्कारं चितः अस्ति गुरुग्राम वास्तव्यः डॉक्टर CR नागपालः। परिष्कृतं गीतानुवादं स्वरसज्जया साधितवत्यौ गान निपुणे यशः श्रीः तेजः श्रीश्च। स्फुरितं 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 कुद्रुक्पतनं भूयात् विद्युत्पतनं भूयात् कुद्रुक्पतनं भूयात् विद्युत्पतनं भूयात् बद्ध्वा किङ्किणिरहं धृत्वानुपुरोऽहं बद्ध्वा किङ्किणिरहं धृत्वानुपुरोऽहं सदोलं नर्चामि सचक्रं नर्चामि स्फुरितं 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 च स्फुरितं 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 च स्फुरितं स्फुरितं। पश्यत वै पश्यत विदृशो जङ्कारोऽसि अस्यालोचनयोः पश्यत कान्तस्य अनुरागोऽसि अस्या स्वरे वै हन्तव्यदृक्पणत्कारोऽस्ति प्रियस्मरणेषु एतद्हृदयमशान्तमस्ति। भालस्य तिलके सावस्ति पक्ष्मणोर्निद्रायामसौ तनुमनसोते सौ त्वदृत्कम्पेऽप्यसावस्ति वलया छन छन रवसास्ति कङ्कणक्वणने कवणने सहि वलया छन छन रवसास्ति कङ्कणक्वणने कवणने सहि बद्ध्वा किङ्किणिरहं धृत्वानुपुरोऽहं सदोलं नर्चामि सचक्रं नर्चामि स्फुरितं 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 च स्फुरितं स्फुरितं। सुमधुरं गीतं। दर्शकाः, गीतानुवाद स्पर्धा श्रृंखलायाः यथावत् प्रवर्तनार्थं स्पर्धा गीतम् अभिनवम् उपस्थापयामः। एतद् राम करे हो राम करे ऐसा हो जाए मेरी निंदिया तोहे मिल जाए मैं जागूं तू सो जाए मैं जागूं तू सो जाए हो। एतस्य
एतस्य गीतस्य गेयतानुकूलाः मौलिकानुवादाः भवद्भिः दर्शकैः एतस्य मासस्य 16 दिनाङ्कं यावत् वार्तावल्यै प्रेषणीयाः। निर्णयः तावत् तदनु एतस्य एव मासस्य 21 दिनाङ्के उद्घोषयिष्यते। प्रिय वीक्षकाः, अनूदितं संस्कृतगीतम् अथ स्वीयां प्रतिक्रियां च प्रेषयितुम् अस्मदीयम् अन्तर्जालीय सङ्केतादिकम् अवधारयन्तु। दर्शकाः, सम्प्रति यथाक्रमं प्रस्तुतेः उपसंहरणकालं प्रति समायाताः वयम्। अतः वार्तावल्याः एतं विशेषाङ्कं समापयितुम् अनुज्ञापयन्तु भवन्तः। तावदग्रिमम् अङ्कम् आदाय पुनः उपस्थास्यामः। नमो नमः। तेभ्यो न कदाचित् भवदूरम् सीमान्ते भरसिन्दूरम् भुजयोः तस्य पुष्पं हि त्वम् धूलिरहमस्मि पदयोः मात्रम् बद्ध्वा किङ्किणिरहं धृत्वानुपुरौऽहं बद्ध्वा किङ्किणिरहं धृत्वानुपुरौऽहं सदा नृत्स्यामि सचक्रं नृत्स्यामि स्फुरितं हृत्स्फुरितं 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 हस्फुरितं हृत्स्फुरितं चित्स्फुरितं हृत्स्फुरितं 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 हस्फुरितं हृत्स्फुरितं चित्स्फुरितं हृत्स्फुरितं